सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। दशमः श्लोकः। लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी तु मूर्धतः सार्धमेव करणैर्निरीयते। पदच्छेदः। लिङ्गदेहम् अपि सन्त्यजन् अथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी तु मूर्धतः सार्धम् एव करणैः निरीयते। अन्वयः। निराग्रहः अथो लिङ्गदेहम् अपि सन्त्यजन् परे त्वयि लीयते। ऊर्ध्वलोककुतुकी तु मूर्धतः करणैः सार्धमेव निरीयते। नवमे श्लोके सद्योमुक्त्याग्रही क्रममुक्त्याग्रही इति द्विविधः दृष्टः। निराग्रहः सद्योमुक्त्याग्रही भवति। ऊर्ध्वलोककामः क्रममुक्त्याग्रही च भवति। अथ निराग्रहाणाम् ऊर्ध्वलोककुतुकिनां च मिथः परस्परं भेदं वर्णयति। नवमश्लोकपर्यन्तं यत् वर्णितं तत्सर्वं निराग्रहाणाम् ऊर्ध्वलोकाभिलषिणां च योगिनां समानम् आसीत्। अथ तयोः विशेषणं वक्तुम् आरभते कविः। प्रथमं सूचीकटाहन्यायेन निराग्रहस्य विशेषं वदति। निराग्रहः निर्गतः आग्रहः यस्मात् सः। आग्रहः इत्युक्ते ब्रह्मलोकादि भोगाभिलाषः। तद्रहितः आग्रहरहितः निष्कामः सद्यो मुक्तिकामः सः परं पदमेव इच्छति। अथो अथ इत्येव अर्थः। अनन्तरं मङ्गल अनन्तर आरम्भ प्रश्नकार्येषु अथो अथ इति कोशे। कस्य अनन्तरम्? अनिलम् अथवा प्राणवायुं भ्रूमध्यम् आरोप्य अधिरोप्य मुहूर्तार्धं किञ्चित् कालं तत्र स्थापयित्वा तदनन्तरम् इति भावः। निराग्रहः अथो। भ्रूमध्ये इति कथमुच्यते? भागवतस्य कांश्चन श्लोकान् वयं नवमश्लोकस्य अध्ययनावसरे ज्ञातवन्तः। तत्र किमग्रे इति पश्यामः। तस्मात् भ्रुवोरन्तरम् उन्नयेत निरुद्धसप्त आयतनोऽनपेक्षः स्थित्वा मुहूर्तार्धम् अकुण्ठदृष्टिर्निर्भिद्य मूर्धन् विसृजेत् परं गतः। अर्थः तस्मात् तालुमूलात् विशुद्धिचक्रतः नवमश्लोकस्य अध्ययनावसरे एतावत् तालुमूलपर्यन्तं कथमिति वयं दृष्टवन्तः। तु तालुमूलात् भ्रुवोः अन्तरम् आज्ञाचक्रं प्रति प्राणवायुम् उन्नयेत। तालुमूले प्राणगतेः सप्तमार्गाः सन्ति। श्रोत्रद्वारे, नेत्रे, नासिकाद्वारे, मुखं च सप्त। तान् निरुध्य निरुद्धसप्तासु अयनः। यदि सः साधकः स्वर्गादिभोगानां
अनपेक्षः, अत्र नारायणीये निराग्रहः इति शब्दः प्रयुक्तः। यदि अनपेक्षः, निष्कामः, निराग्रहः, तर्हि अकुण्ठदृष्टिः, प्रतिबन्धशून्यः सः परब्रह्म एव लक्ष्यीकृत्य मुहूर्तार्धं तत्र भ्रूमध्ये स्थित्वा पश्चात् मूर्धन् ब्रह्मरन्ध्रं निर्भिद्य परं ब्रह्म गतः प्राप्तः सः देहम् इन्द्रियाणि च विसृजेत्, सूक्ष्मशरीरमपि त्यजेत् इत्यर्थः श्लोकस्य। गीतायामपि श्लोकोऽस्ति। प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् इति। मरणकाले अचलेन, चलनवर्जितेन मनसा भक्त्या युक्तः योगबलेन समाधिजनितेन चित्तस्थैर्यलक्षणेन योगबलेन युक्तः योगी चित्तं हृदयपुण्डरीके वशीकृत्य ततः ऊर्ध्वगामिन्या नाड्या भूमिजयक्रमेण भ्रुवोः मध्ये प्राणमावेश्य तत्र स्थापयित्वा सम्यक् अप्रमत्तः सन् सः तं परं पुरुषम् उपैति, प्राप्नोति। सः निराग्रहः योगी लिङ्गदेहमपि सन्त्यजन्, सूक्ष्मशरीरमेव लिङ्गदेहः इति उच्यते। पञ्चप्राणमनोबुद्धि दशेन्द्रियगणात्मकं सूक्ष्मशरीरम् इति लक्षणमुच्यते। श्रीशङ्करभगवत्पादाचार्यप्रणीते तत्त्वबोधः इति ग्रन्थे शरीरत्रयस्य विवरणं यद्दत्तं तज्जानीमः। स्थूलशरीरं किम्? पञ्चीकृतपञ्चमहाभूतैः कृतं सत्कर्मजन्यं सुखदुःखादिभोगायतनं शरीरम् अस्ति, जायते वर्धते विपरिणमते अपक्षीयते विनश्यतीति षड्विकारवत् एतत् स्थूलशरीरम्। अर्थात् पृथिव्यादि पञ्चमहाभूतानां पञ्चीकरणेन निर्मितं तत् सत्कर्मजनितं, सत्कर्मजन्यं सुखदुःखादि अनुभवस्य आधारः अस्ति, जायते वर्धते विपरिणमते अपक्षीयते विनश्यतीति षड् विकारसहितम् इदं शरीरं स्थूलशरीरम् इति उच्यते। अवगन्तुं क्लेशो नास्ति, यतः नेत्राभ्यां द्रष्टुं शक्यते स्थूलशरीरम्। सूक्ष्मशरीरं किम्? अपञ्चीकृत पञ्चमहाभूतैः कृतं सत्कर्मजन्यं सुखदुःखादि भोगसाधनं पञ्चज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि पञ्चप्राणादयः मनश्चैकं बुद्धिश्चैका एवं सप्तदशकलाभिः सह यत् तिष्ठति तत् सूक्ष्मशरीरम्। पञ्चज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि पञ्चप्राणादयः मनः बुद्धिः एवं सप्तदशकलाभिः सह यत् तिष्ठति तत् सूक्ष्मशरीरम्। पञ्चज्ञानेन्द्रियाणि कानि? श्रोत्र त्वक् चक्षुः रसना घ्राणम् इति पञ्चज्ञानेन्द्रियाणि। पञ्चकर्मेन्द्रियाणि कानि? वाक् पाणि पाद पायु उपस्थानि इति पञ्चकर्मेन्द्रियाणि। पञ्चप्राणादयः प्राणोपानः समानश्चोदानव्यानौ च वायवः। प्राणः अपानः समानः उदानः व्यानः। कारणशरीरं किम्? अनिर्वाच्यानादि अविद्यारूपम्, अविद्या मायारूपं
शरीरद्वयस्य स्थूलसूक्ष्मशरीरयोः शरीरद्वयस्य कारणमात्रं सत् स्वरूपाज्ञानं निर्विकल्पकरूपं यदस्ति तत्कारणशरीरम्। तस्मिन् कारणशरीरे सर्व इन्द्रियबुद्धिवृत्तिः प्रलीयते यथा सुषुप्तौ। आत्मा कः? स्थूलसूक्ष्मकारणशरीराद्व्यतिरिक्तः पञ्चकोशातीतः सन् अवस्थात्रयसाक्षी सच्चिदानन्दस्वरूपः सन् यस्तिष्ठति स आत्मा। अस्तु, अत्र निराग्रहः अथो लिङ्गदेहमपि सन्त्यजन्, लिङ्गदेहमपि इति। तर्हि अन्यत् किम्? अपि इत्यनेन स्थूलशरीरस्य परिग्रहः, समुच्चयः। स्थूलशरीरत्यागेन सह सूक्ष्मशरीरमपि लिङ्गदेहमपि सन्त्यजन्, सम्यक् पुनरावृत्तिः यथा न भवति तथा त्यजन्, त्यक्त्वा इति। यः सद्यो मुक्तिम् इच्छति सः न केवलं स्थूलशरीरं सूक्ष्मशरीरमपि त्यक्त्वा परे लयं प्राप्नोति। किमर्थम्? अपुनरावर्तये त्यजन्, पुनर्जन्म सः न इच्छति। तु लिङ्गदेहमपि सन्त्यजन् परे, परस्मिन् ब्रह्मणि, परब्रह्मस्वरूपे, परब्रह्मात्मके त्वयि भगवति विष्णौ श्री गुरुवायुपुरनाथे लीयते, लयं गच्छति। मूर्धनि विभिद्य त्वत्सायुज्यं प्राप्नोति। यथा ज्योतिः ज्योतिषि लीयते, यथा तेजः तेजसि लीयते, तथा त्वत्सायुज्यं प्राप्नोति। लीङ् श्लेषणे इत्यस्मात् लट्लकारे आत्मनेपदे प्रथमपुरुषे एकवचनं रूपं लीयते, सायुज्यं प्राप्नोति। एतावता निराग्रहस्य गतेः वर्णनानन्तरं साग्रहस्य विशेषमाह। साभिलाषस्य विशेषं वदति कविः। पश्यामः। ऊर्ध्वलोककुतुकी तु। ऊर्ध्वलोकाः ब्रह्मादिलोकाः, तेषु कुतुकी, ऊर्ध्वलोकेषु कुतुकी। कुतुकिन् शब्दः नकारान्तपुल्लिङ्गशब्दः। ब्रह्मलोकादिषु ऊर्ध्वलोकेषु साभिलाषः ब्रह्मादिलोकानुभव कौतुकवान्। यः ब्रह्मादिलोकान् इच्छति, तत्रत्यान् भोगान् अनुभवितुम् आग्रहः अस्ति, सः। तु शब्दः अयं वैलक्षण्ये विशेषे निराग्रहतः साग्रहस्य वैशिष्ट्यं सूचयति। ऊर्ध्वलोककुतुकी तु मूर्धतः, मूर्धनि, मूर्धतः यथा वृक्षतः, तसि प्रत्ययः निर्भिद्य तद्द्वारेण, ब्रह्मरन्ध्रद्वारेण, मूर्धतः करणैः सार्धम्, इन्द्रियैः सह, अर्थात् सूक्ष्मशरीरेण सह अथवा लिङ्गदेहेन सह निर्गच्छति। करणैः सार्धं, लिङ्गदेहेन सार्धं निर्गच्छति। पञ्चप्राणैः, प्राणपञ्चकैः, मनसा बुद्ध्या इन्द्रियदशकैः युक्तेन सूक्ष्मशरीरेण सह। किमर्थं तथा करोति? ऊर्ध्वलोकानां सुखम् अनुभवितुं लिङ्गदेहः अपेक्ष्यते, अतः करणैः सह, करणैः सह एव, करणैः सार्धमेव, न तु निराग्रहः इव सूक्ष्मशरीरं विहाय इति एवकारस्य अर्थः। यः क्रममुक्तिम् इच्छति सः ब्रह्मादिलोकान् अनुभवितुं सूक्ष्मशरीरेण सह
ब्रह्मरन्ध्रं भित्त्वा निर्गच्छति। स्थूलशरीरमेव त्यजति सः। निरीयते निर्गच्छति। ब्रह्मरन्ध्रान्तं स्थितायाः सुषुम्नानाड्याः सूर्यरश्मेः च नित्यसम्बन्धत्वात् जीवः तद्द्वारा गच्छति। ब्रह्मरन्ध्रान्तम् आगत्य सूर्यरश्मिद्वारा सूर्यरश्मिभिः सह बहिः निर्गच्छति इति भावः। निरुपसर्गात् ईङ्गतौ इत्यस्मात् लट्लकारे आत्मनेपदे प्रथमपुरुषैकवचनं रूपम् निर्याणं करोति। ब्रह्मलोकादिभोगरहितः सद्यो मुक्तिकामः प्राणवायुं भ्रूमध्यम् अधिरोप्य तत्र मुहूर्तार्धं स्थापयित्वा तदनन्तरं पञ्चप्राणमनोबुद्धि दशेन्द्रियगणात्मकं सूक्ष्मशरीरमपि पुनरावर्तिः यथा न भवति तथा सम्यक् त्यजन् परस्मिन् ब्रह्मणि भगवति सायुज्यं प्राप्नोति। अथ ब्रह्मलोकादिषु साभिलाषः तु मूर्धनि निर्भिद्य तद्द्वारा इन्द्रियैः सार्धमेव निर्गच्छति इति सारः। इतोपि सरलीकृत्य वदामि। निर्विकल्पसमाधिविजयानन्तरं योगी प्राणवायुं जीववायुं मूलाधारतः क्रमेण शनैः शनैः एकमेकं चक्रम् अधिरोप्य भ्रूमध्ये स्थापयति। इदानीं योगिनः विकल्पः अस्ति, सद्यो मुक्तिः अथवा क्रममुक्तिः। सद्यो मुक्तिम् इच्छति चेत् तस्य साक्षात् ब्रह्म परमचैतन्यप्राप्तिः। क्रममुक्तो किं भवति? ऊर्ध्वलोकम् एकैकं गत्वा तत्रत्यान् सर्वान् भोगान् भोक्तुम् अवसरः अस्ति। सद्यो मुक्तिं यः इच्छति सः निर्विकल्पसमाधिविजयानन्तरम् अत्यल्पकालं यावत् भ्रूमध्ये प्राणवायुं स्थापयित्वा तदनन्तरं स्थूलशरीरेण सह पञ्चप्राणान् मनः बुद्धिं दशेन्द्रियाणि च त्यजति, ब्रह्मणि लयं प्राप्नोति। अज्ञानरूपम् अविद्यारूपं कारणशरीरं तु आत्मज्ञानप्राप्तो एव तदा एव नश्यति। यः योगी क्रममुक्तिं विकल्पयति सः सूर्यलोकः, सूर्यदेवस्य प्रदेशः, ब्रह्मलोकः इत्यादिषु ऊर्ध्वलोकेषु गत्वा आनन्दम् अनुभवति। तदर्थं सः योगी सूक्ष्मशरीरेण सह गच्छति। श्रीमद्भागवते द्वितीये स्कन्धे द्वितीये अध्याये एतेषां विवरणमस्ति। यदि प्रयास्यन् नृपपारमेष्ठ्यं वैहायसानाम् उत यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेन् मनसेन्द्रियैश्च। यदि योगी ब्रह्मलोके वा आकाशचारिणां सिद्धानां विहारस्थानेषु वा अष्ट ऐश्वर्यस्थानेषु वा प्रयातुमिच्छति तर्हि सः देहत्यागसमये मनः इन्द्रियाणि च न त्यजेत्। तत्रत्यान् भोगान् अनुभवितुं मनसा इन्द्रियैः च सह एव गच्छेत् इत्यर्थः श्लोकस्य। सूचीकटाहन्यायः इति पदम् आरम्भे सूचितवती, श्रुतवन्तः इति मन्ये। कोऽस्ति सः न्यायः? कस्मिन् सन्दर्भे प्रयुज्यते? नारायणीयपठनव्याजेन न्यायमपि एकं पठामः। बहुकालसाध्यकार्यं, बहुपरिश्रमसाध्यकार्यम् अस्ति, तथा अल्पकालसाध्यं, स्वल्पपरिश्रमसाध्यकार्यं च अस्ति। एवं कार्यद्वयमस्ति चेत् किं कार्यं प्रथमं क्रियते? स्वल्पपरिश्रमसाध्यं कार्यं प्रथमं क्रियते ननु? तादृशं सन्दर्भं
सूचयितुम् अयं न्यायः। कश्चित् पुरुषः कटाहं निर्मातुं लोहकारस्य समीपम् आगतवान्। द्वितीयः कश्चन सूचिं क्रेतुं निर्मातुं वा आगतवान्। लोहकारः किं करोति प्रथमं? सूचिं निर्माय ददाति प्रथमं। पश्चात् कटाहनिर्माणं करोति। यतः सूचीनिर्माणकार्यम् अल्पकालसाध्यमस्ति, सरलं कार्यमस्ति। अत्र नारायणीयसन्दर्भे आचार्याः किमर्थं सूचयन्ति तं न्यायम् इति चेत् निराग्रहस्य साक्षात् सायुज्यमेव, बहु वक्तव्यमिति नास्ति। अतः तत् पङ्क्तिद्वयेन प्रथमं समाप्य अनन्तरं क्रममुक्तिं क्रमेण वर्णयति। अस्तु, समापयामः। लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी तु मूर्धतः सार्धमेव करणैर्निरीयते। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।